अग्रे चरकगणतः श्रीकृष्णः। एतादृशं सर्वत्र करणीयम्, एकस्य मात्रमेव न करणीयम्। अन्तिमे एतस्य गणस्य शक्तिवर्धनार्थं भरतगणतः शिवलिङ्गः। न देशभक्ति भावना आधुनिक न्यूना एव इति वक्तुं कपिलतः समन्विता। आमामामां न्यूना एव समन्विता यत् सत्यमेव इति वक्तुं राघवेन्द्रः आगच्छति। पतञ्जलिः तथैव जैमिनिगणतः अभिरामी भगिनी। अन्तिमे आगच्छति, क्लैमेक्स् मध्ये आगच्छति अस्माकं पाणिनिगणतः अनुश्री भगिनी। सामान्यतः एतेषु वादमण्डपेषु वयं पश्यामः चेत् निर्णायकस्य बहु प्राधान्यमस्ति। निर्णायकः एव वादप्रतिवादं सर्वं श्रुत्वा अन्तिमे वयं किं सोम्म स्थापयित्वा तीर्पु दास्यति। एवम् अस्माकं संस्कृतभारत्याः सालमन् पापया महोदयः श्रीमान् आर् महोदय रामचन्द्र महोदय वेदिकाम् अलङ्करोतु, अस्माकं निर्णायकः भवतु इति प्रार्थयामि। महोदयः प्रायः प्रतिवर्षमपि अस्माकम् आस्थान सालमन् पापे अस्ति। भवत्सदृशमपि अहमपि एतं वादमण्डलं द्रष्टुं बहु उत्सुकः अस्मि। भवन्तः उत्सुकाः वा? इतोपि उच्चैः शब्दं कुर्मः। अहं नियमान् इदानीं वदामि, तदनन्तरम् आर् महोदयः अपि वदिष्यति। पुरतः अस्माकं व्यजनानि सन्ति चेत् पर्याप्तम्। अत्रापि व्यजनानि चिन्ता नास्ति। लैट् नास्ति स्टेज् किमपि न कुर्यात् उपविशत् आगत्य सर्वमपि ज्वलति एव। अस्ति इति पार्श्वे अधिकं चलति। अस्ति इति पार्श्वे अधिकं ज्वलति। अस्तु, एकः वक्ता अस्ति, तस्य प्रथमं निमेषत्रयं दीयते। एकस्य वक्तुः निमेषत्रयं प्रथमं, तदनन्तरं घण्टानादः भविष्यति, तदनन्तरं तस्य एकनिमेषान् यावत् समयः लभ्यते। आहत्य अधिकाधिकं निमेषचतुष्टये तेन समापनीयमस्ति। निमेषचतुष्टये अभ्यन्तरे तेन समापनीयमस्ति। ततोधिकं गच्छति चेत् सः तस्य परिगणना न भवति। अस्तु वा? अग्रिमं सर्वमपि आर् महोदय भविष्यति।
संस्कृत भक्तानां सर्वेषां कृते प्रथमं करताडनेन अस्माकम् आनन्दं निवेदयामः। सामान्यं तमिळ्नाडु मध्ये पट्टिमण्ड्रम् इति अस्ति, बहु प्रसिद्धं भवति। भाषणकर्तॄणां भाषणम् अस्माकम् आनन्दं जनयति। तादृशं केवलं तमिळ् मध्ये एव एतत् साध्यं वा इति चेत् संस्कृतमाध्यमेन अपि एतत् साध्यम् इति निरूपयितुम् अद्यतनकार्यक्रमः अस्ति। सामान्यं तमिळ् मध्ये मण्ड्रम् इति चेत् एकं स्थानं, केन्द्रम् इति वदामः, नीतिमण्ड्रम् इति वदामः। यत्र नीतिविषये विचारः भवति तत् स्थानम्। एवमेव पट्टिमण्ड्रम् इति यदा वदामः, पाट्टिमण्ड्रम् न, पट्टिमण्ड्रम्, यदा पट्टिमण्ड्रम् इति वदामः, एकस्मिन् विषये जनाः विचारं यत्र कुर्वन्ति तत् स्थानं पट्टिमण्ड्रम् इति वदामः। अत्र विषयः दत्तः अस्ति, आधुनिकयूनां देशभक्ति भावना अधिका जाता इति एकस्मिन् पक्षे स्वकीय विचारान् वक्तुं चत्वारः समागताः, चतुराः चत्वारः सन्ति। एवमेव यदि वयं समाजं पश्यामः, एवं नास्ति, न्यूनता एव अस्ति इति स्वकीय विचारान् प्रतिपादयितुं पुनः अत्र चत्वारः समर्थाः सन्ति। यदा देशभक्ति विषये पश्यामः, स्वतंत्र आंदोलन समये अस्माकं पूर्वजाः अत्यंत त्यागपूर्ण जीवनं कृत्वा अस्माकं कृते स्वतन्त्रं दत्तवन्तः। अधुना विभिन्न क्षेत्रेषु, विभिन्न कार्येषु अस्माकं युवकाः कार्यं कुर्वन्तः सन्ति। यद्यपि भिन्नानि कार्याणि कुर्वन्ति, तथापि तेषां श्रद्धा, तेषां मनसि देशविषये चिन्तनम् अस्ति वा, देशरक्षणदृष्ट्या चिन्तनम् अस्ति वा, देशस्य विकासविषये चिन्तनम् अस्ति वा इति पश्यामः, अस्ति एव। अन्य कार्य अपेक्षया तेषां देशभक्ति विषये अधिक श्रद्धा अस्ति इति वयं वक्तुं शक्नुमः। तस्य उदाहरणानि एते चत्वारः वदन्ति। देशभक्ति भावना अधिका एव अस्ति इति। किन्तु यथा एकनाटकस्य पक्षद्वयम् अस्ति किल, एवमेव समाजं पश्यामः। समाजे अद्यतन युवकाः तादृश श्रद्धां न कुर्वन्ति। स्वार्थता अस्ति, नो चेत् तत्र कलाचारः एव नास्ति, संस्कृतिः एव नास्ति, देशविषये चिन्तनं नास्ति। एतादृश जनाः अपि सन्ति। तेन कारणेन अस्माकं समाजे यूनां मध्ये देशभक्ति भावना न्यूना इति वक्तुम् अत्र चत्वारः सन्ति। यदा वयं वदामः, पूर्वं समयस्य दृष्ट्या उक्तमस्ति, आगच्छन्तु निमिषत्रयं स्वकीय विचारान् वदन्तु। यदा घण्टारवः भवति तर्हि का सूचना इति चेत् इतोपि एकनिमेषः एव अस्ति इति मनसि निधाय यः विषयः वक्तव्यः तस्य समापनदृष्ट्या
एकनिमेषं स्वीकरोतु। धैर्यपूर्वं वदन्तु, भवन्तः समर्थाः एव। पूर्वमेव विचारमपि कृतवन्तः स्युः, अतः स्वकीयविचारान् अत्र प्रतिपादयन्तु, अस्मान् सर्वान् तोषयन्तु इति उक्त्वा एकैकम् इदानीम् अहं क्रमशः आह्वयामि। इदानीम् आरम्भे अधिका जाता इति पक्षतः वदति, अनन्तरं न्यूना जाता इति परस्परम् एकैक विचारः भवति। आधुनिक यूनां देशभक्ति भावना अधिका जाता एव इति वक्तुं गणादगणतः अश्वती भगिनी। आधुनिक युवकाः अस्माकं देशस्य इतिहासविषये सम्यक् जानन्ति। अस्माकं संघर्षः स्वतन्त्रता वाचीनां प्राप्तविजयाः आमूलम् अस्माकं यूनां हृदये वर्तते एव। विशेषतया युवकाः आधुनिकविषय विचक्षणाः करेण्ट् अफेर्स् भवन्ति। राजनीतिः सामाजिकसमस्यानां विषये समयेपि जानन्ति एव। ते अपि दायित्ववन्तः एवम् सामाजिकाः युवनिर्वाचकानामेव आधुनिकसमाजे अस्ति। एतदेकमेव पर्याप्तं तेषां देशभक्तेः प्रमाणाय। अतः अस्माकं युवकानां हृदये देशभक्तिः अस्ति। उत्तमम्। अल्पारम्भः क्षेमकरः इति एकवाक्यमस्ति। अतः अहं किञ्चित् आरम्भं करोमि, किन्तु अवशिष्टं मम मित्राणि वदन्ति इति अल्प आरम्भं कृतवती अस्ति। तेषां पक्षतः यूनां देशभक्तिभावना अधिका एव इति उपस्थापनं कृतवती अस्ति, किन्तु यदा विचारं कुर्मः एवं नास्ति, तत्र न्यूनता एव अस्ति इति स्वकीयविचारान् प्रतिपादयितुम् आगच्छति कपिलगणतः समन्विता भगिनी। नमस्ते। आधुनिकयुगे युवकानां देशभक्तिः न्यूना इत्यस्मिन् विषये अहं सम्भाषणं कर्तुं गच्छामि। आधुनिककाले तु युवकाः इदानीं विदेशं प्रति एव गच्छन्ति, तत्र सेटल् भवन्ति इत्येव। इदानीं संस्कृतिवर्धकं सेलं प्रशिक्षणे अपि युवकानां न्यूनता दृश्यते। इदानीम् अत्र कस्यापि दूरवाणी, युवकानां दूरवाणी, वस्त्रं, पादरक्षा सर्वं पश्यति चेत् विदेशात् एव आगतं, भारतीयं तु किमपि नास्ति। इदानीं तु पूर्वं सकुटुम्बं वयं यदा भोजनशालां गच्छामः तदानीम् अन्नं, क्वथितं, सारः, व्यञ्जनम् इत्यादि भोजनं वयं खादामः। किन्तु इदानीम् आधुनिककाले वयं किं खादामः? बर्गर्, पिज़्ज़ा, अनन्तरं कोला, पेप्सी इत्यादि विदेशपानीयानि एव वयं पिबामः। अनन्तरम् इदानीम् आधुनिककाले तु वयं दृष्टवन्तः यत् सर्वगृहे अपि यदा जन्मदिनस्य अवसरः आगच्छति तदानीम् एक केक् स्वीकुर्मः, तत्र नाम लिखित्वा तत्र किञ्चित् सिद्धादिका सर्वे स्थापयित्वा तद् निर्वाप्य हैप्पी बर्थडे इत्युक्त्वा गीतं, तद् अस्माकं संस्कृतसंस्कार भारतसंस्कारस्य तावद्युचितं नास्ति। किन्तु एवमेव कुर्मः। पूर्वं सर्वं जन्मदिनमिदम् इत्येव वयं सम्भाषणं वयं गायामः स्म।
अनन्तरम् इदानीन्तन विद्यालयेषु आङ्ग्लेयभाषायाः एव उपयोगः भवति। इदानीन्तन ऐतिहासिकपुस्तकेषु वयं पश्यामः जॉर्ज त्रीणि, जॉन् 2 इत्युक्ते बहु वैदेशिकानां विषये उक्तमस्ति। अस्माकं भगत् सिंहस्य विषये तत् किमपि उक्तमेव नास्ति। इति कारणेन आधुनिककुले ऐतिहासिकं भारतस्य इतिहासविषये तु किमपि उक्तमेव नास्ति। अनन्तरं पूर्वं भगत् सिंहः तु स्वप्राणं भारतस्य कृते त्यक्तवान्, किन्तु वयम् इदानीमेव अङ्गुलीमपि चालयितुं न शक्नुमः अस्माकं भारतस्य कृते। वयम् इत्युक्ते युवकाः। अत्र ये युवकाः सन्ति तत्र के वक्तुं शक्नुवन्ति भगतसिंहस्य गृहं कुत्र आसीत् इति? के वक्तुं शक्नुवन्ति स्वामी विवेकानन्दस्य उत्तम प्रसिद्ध वचनानि किम् इति? युवकाः नास्ति, वक्तुं न शक्नुवन्ति। कारणम् इदानीन्तन युवकानां मध्ये भारतस्नेहः अनन्तरं संस्काराः तु न्यूनः एव। इदानीम् अहं यद् वक्तुम् इच्छामि यद् आधुनिककाले तु इदानीं संस्कारः भारतदेशभक्तिः तु न्यूना एव, किन्तु वयं किञ्चिदपि समाप्य सम्यक् कुर्मः न कुर्मः अपि। धन्यवादः। आधुनिकयूनां जीवनशैलीं पश्यामः। वैदेशिक नाम विदेशदृष्ट्या एव तेषां शैली अस्ति। भोजने वा भवतु, वस्त्रधारणे वा भवतु, पादरक्षाधारणे वा भवतु, विचारे वा भवतु, सर्वत्र विदेशदृष्टिः एव, स्वदेशदृष्टिः नास्ति। तेन कारणेन तेषां देशभक्तिभावना न्यूना इति समर्थनं कृतवती। किन्तु एवं नास्ति। किमर्थम् असत्यं वदति? सम्यक् समाजं पश्यतु। अत्र यूनां देशभक्तिभावना अधिका एव इति स्वपक्षतः प्रतिपादयितुं गौतमगणतः तेन्मொழி भगिनी तेनाக வழிய போகிறார்। सभा मंडपाम् उपविश्य जनाः विवाद सभा अधिपतिः सर्वेभ्यः नमस्कारः। आश्चर्यं भवति किल? इदानीं कति युवकाः युवत्यः अस्माकं भारतदेशे देशसेवायां तान् अर्पयन् सन्ति। कथं प्रतिवादिनः न्यूनम् इति वदन्ति? तत् दोषः कथमिति अहं निरूपयामि। अब्दुल कलाम महोदयः उक्तवान्, देशसेवायां मृत्वा तेजां जीवान् त्यक्तुं युवकाः भारतदेशैव सन्ति इति सत्यम्। अग्निपथ योजनायां यथा भारतस्य प्रथममन्त्री आहूतवान् तथा सहस्राधिकाः युवकाः तेषां गृहं त्यक्त्वा गच्छन्ति। इसरो मध्ये इदानीं युवकसैन्यः विरामं विना कार्यं कुर्वन्ति स्म। किमर्थम्? अस्माकं देशम् अस्ट्रो टेक्नालजी मध्ये उन्नयितुम् एव। 10 वर्षाः पूर्वं युवकाः मतदानार्थम् अधिकं न गतवन्तः, किन्तु इदानीं तेषां मतदानमेव अधिकम् अस्ति। उदाहरणार्थम् एक उत्तम IPS ऑफिसर सिंह समानस्थानं त्यक्त्वा अस्माकं तमिळुनाडु मध्ये राजनीतिज्ञः अभवत्। नटाः परितः अपि तादृशजनाः नास्ति। एतस्य परितः सदा युवकाः युवत्यः सन्ति। कारणं किम्? तस्य देशविश्वासं दृष्ट्वा ते अपि सह समानं देशसेवा कर्तुम् आगच्छन्ति। अस्मिन् विश्वे कुत्रापि गत्वा पश्यन्तु, सर्वप्रदेशे अपि सर्व विभागापि च अस्माकं युवकाः प्रथमस्थाने सन्ति। तथापि तेषां देशविश्वासं कथमस्ति इति अस्माकं भारत प्रथममन्त्री गमन देशे वयं पश्यन्ति स्म। एतदनन्तरं पश्यन्तु, किञ्चित् कालात्
भारतदेशे ज्येष्ठाः सर्व मार्गदर्शनार्थं युवकाः युवत्याः कार्यार्थं च एव भविष्यन्ति। यथा अस्माकं प्रधानमन्त्री उक्तवान् तथा भारतदेशं विश्वगुरुं करिष्यन्ति। एकवाक्यम् उक्त्वा अहं समापयामि। स्वामी विवेकानन्द उक्तवान् युवकशतं ददातु अहं देशस्य परिवर्तनं करिष्यामि इति। तदर्थम् एषः कालः तमिळ् भाषायाम् एकवचनमस्ति। पूर्णे कन्नै मूडिनाल् भूलोकम् इरुण्डु विडुमो। कृपया नेत्रयोः उन्मीलनं कृत्वा सम्यक् पश्यन्तु प्रतिवादिनः। नीतिमान् भवान् अपि। धन्यवादः। यूनां देशभक्ति भावना अधिका इति उदाहरणसहितम् उक्तवती। अग्निपथ् तत्र सैनिकानां चयनदृष्ट्या नूतन गण रचना कृता। तत्र अधिकाः युवकाः भागं स्वीकर्तुम् अहमहमिकया योजिताः सन्ति। एवम् एकं कार्यं पश्यामः। तत्र यूनां शक्तिः अधिका अस्ति, तेषां श्रद्धा अधिका अस्ति। तेन कारणेन भक्ति भावना अधिका एव। स्वामी विवेकानन्दः उक्तवान् किल, 100 युवकानां दानं मह्यं ददातु अथवा मां प्रति प्रेषयतु, सम्पूर्ण लोकस्य परिवर्तनं करोमि इति। भवन्तः न स्मरन्ति वा, न जानन्ति वा? वयं भवामः, अस्माकं देशः भारतदेशः जगद्गुरुस्थाने भविष्यति। तादृश युवक शक्तिः अस्ति इति प्रतिपादितवती। एतत् सत्यं वा? किमर्थम् असत्यं वदति? किमर्थं तेन्मொழி एवं वदति? मम मोळि भिन्नमस्ति इति वक्तुम् आगच्छति। पतञ्जलिगणतः राघवेन्द्रः नमः सभायै सभापतिभ्यश्च। विषयः तु एवमस्ति, राष्ट्रे देशस्य विषये आधुनिकजनानां मनसि न्यूनता इति। यद्यपि विवेकानन्दः इत्यादि उक्तवन्तः, किन्तु तस्य वचनस्य पालनं वा इदानीम् अस्ति वा इति चेत् किञ्चित् कष्टकरमेव। अस्तु, तद् विषये अनन्तरं गच्छामः। एकं राष्ट्रस्य वा भवतु, देशस्य भक्ति वा भवतु, किं भवति, विद्याम् आधारीकृत्य एव भवति। सा विद्या इदानीं सम्यक् अस्ति वा इति चेत् न। कुतः? यतः इदानीं विद्यां पठितुमपि जातिप्रमाणपत्रम् इति एकम् अपेक्षितमेव। तद् विना पठितुं न शक्नुमः। पूर्वं तु तथा न आसीत्। एकेपि वा भवन्तु, इष्टमस्ति चेत् पाठयामः इति आसीत्। इदानीं तथा न। जातिप्रमाणपत्रम् अस्ति चेदेव अन्तःप्रवेशः इति नियमः अस्ति। पुनश्च संस्कृतिः तु आधारः एव। इदानीं संस्कृतिः तु विदेशं दृष्ट्वा वयम् आचरन्तः स्मः, ते अस्मान् दृष्ट्वा आचरन्तः स्मः। कीदृशपरिस्थितिः? पुनः अत्र विद्यां पठामः, सा विद्या वा सम्यक् अस्ति वा इति चेत् तदपि सम्यक् नास्ति। कुतः? अस्माकं देशे विद्यमान विद्या एव, किन्तु अस्मान् न बोधयति। कुत्रत्यान् बोधयति इत्युक्ते विदेशजनानां धियत्वमेव बोधयति। तत्रापि उदाहरणम् एवं वक्तुं शक्यते, अलेक्साण्डर् इति यः अस्ति तस्य विषये वयं यावत् जानीमः तं पराजयं कारितवान् पुरुषोत्तमः पोरस् इति। तं विषये वयं न जानीमः। तादृशपरिस्थितिः अस्माकं देशे अस्ति। अस्तु, जीवकारुण्य उल्कं मोक्षस्य तिरहुकोल् इति पललर् उक्तवान् अस्ति।
तस्य एवमस्ति शास्त्रे विद्यमान वर्णाश्रमादीन् खण्डनं कृतवान् अस्ति। किमर्थं खण्डनम्? एकत्वं भवेत् इति आधारेण सः खण्डनं कृत्वा एकत्वेन जीवनं यापयामः इति उक्तवान्। किन्तु तं विषयमपि अत्र आधुनिककाले विद्यमान युवकाः न जानन्ति। तादृशपरिस्थितिः अस्ति। पुनश्च इदानीन्तनकाले विद्यमानाः स्वार्थजीवनमेव इच्छन्ति, न तु सकुटुम्बं मिलित्वा वसामः इति। अतः कार्यं कर्तुं वा भवतु, पठितुं वा भवतु, विदेशमेव गच्छन्ति स्वमातापितरोः त्यक्त्वा। एवं गमनसमये एवं गच्छन्ति इति कृत्वा एव सर्वत्र भिक्षुकः वा भवतु अथवा वृद्धाश्रमः वा भवतु अधिकं भवति। एवं च जननी जन्मभूमिश्च स्वर्गादपि करियसि इति एकं वाक्यमपि वयं श्रुतवन्तः। यदि जनन्याः पालनम् एव न कुर्वन्ति तर्हि कुतः देशस्य रक्षणम् एते कुर्वन्ति? पुनः विदेशे गच्छामः चेत् तेषां भाषा भवति चेत् कार्यं प्राप्यते, किन्तु स्वदेशे एव कार्यं प्राप्नुमः चेदपि आङ्ग्लभाषायाः ज्ञानम् अत्यन्तम् अपेक्षा अस्ति। कीदृशम् अस्माकं परिस्थितिः अस्ति इति उक्त्वा गच्छामि। न्यूनता एव अस्ति इति आधुनिक युवकानां परिस्थितिः का? तेषां पठनं मेघालय सिस्टम्, तेषां स्वार्थता एव सर्वथा विदेशगमने एव त्वरा। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति उक्त्वा जनिनी तु ओल्ड एज होम मध्ये संस्थाप्य गच्छन्ति। अतः कथं देशभक्तिः? अतः यूनां देशभक्तिभावना न्यूना एव, अधिका न इति राघवेन्द्रः नरेन्द्रविषये उक्तवान्। इदानीं राघवेन्द्रस्य विषयः भिन्नः। किन्तु एवं नास्ति। भवन्तः सम्यक् समाजं दृष्ट्वा परिशीलयन्तु, इतोपि सम्यक् सूक्ष्मतया पश्यन्तु। तत्र यूनां देशभक्तिभावना अधिका एव इति वक्तुं चरकगणतः कृष्णः आगच्छति। श्रीकृष्णः नमसभायै सभापतिभ्यश्च। लोके अलोपति, होमियो, सिद्ध इत्यादयः अनेकैः चिकित्सासम्प्रदायाः सन्ति। तेषां सर्वेषामपि लक्ष्यं मनुष्याणां स्वार्थजीवनमेव योगचिकित्सापद्धति महत्करं स्थानम् अलङ्करोति। इदानीन्तनयुवकाः योगा पठितुं प्रचरणं कर्तुमपि बहु उत्सुकाः अस्ति। अनन्तरम् आयुर्वेदः इति अस्माकं प्राचीनचिकित्सासम्प्रदायः अस्ति। इदानीम् अद्यतनकाले अपि बहु युवकाः युवत्यः अपि इमान् विषयान् पठितुम् इच्छा अस्ति। तदनन्तरं तस्य प्रचरणमपि कुर्वन्तः सन्ति। अनन्तरम् इदानीम् ISRO मध्ये अस्माकं शास्त्र ये अध्ययनवन्तः ते अपि गतवन्तः। इत्युक्ते होरशास्त्रं, रसगङ्गाधरम् इत्यादि ग्रन्थाः ये अधीतवन्तः तेषामपि ISRO स्वागतं कुर्वन्तः सन्ति। अत्र तमिळ्नाडु मध्ये एकं जल्लिकट्टु नाम एकं संस्कारः आसीत्। ते अस्य निरोधनं करणार्थं केचन प्रयासं कुर्वन्तः। तदानीम् अस्माकं युवकाः अस्माकं संस्कारं संरक्षणनिमित्तम् एकभावेन प्रयत्नं कृत्वा पुनः प्रतिष्ठितं कृताः। अनन्तरं वास्तुशास्त्रं
नाट्यशास्त्रम् इत्यादि ग्रन्थानाम् इदानीमपि युवकाः युवत्याः पठित्वा अस्य प्रचरणं पाठनं पोषणं पालनं च कृतवन्तः सन्ति इदानीमपि। अनन्तरम् इदानीं युवकाः सर्वे राष्ट्रसेवानिमित्तं सैनिकं वा आरक्षकं वा एकम् अस्ति अग्निपथ् नामः एकमस्ति तत्रापि युवकाः सर्वे प्रविष्टवन्तः इदानीमेव। इदानीं गुण्फु इति आयोधनकला सर्वेपि जानेयुः तदपि अस्माभिः एव किन्तु केचन न अङ्गीकुर्वन्ति। अत्र कळरी नाम एकं विशिष्ट आयोधनकला अस्ति। अस्माकं मानसिकं शारीरिकं च पोषणनिमित्तं कळरी बहु विशिष्टमपि अस्ति। तद् इदानीम् अद्यतनयुवकाः युवत्यः सर्वे अपि पाठयित्वा प्रचरणः अपि कुर्वन्तः सन्ति। यदा घण्टानादः भवति इतोपि एकनिमेषात्मकसमयः अस्ति इत्यर्थः। अतः भीत्या त्यक्तव्यं नास्ति। अस्तु, श्रीकृष्णस्य विचारः कः? यूनां योगदानं कुत्र कुत्र अस्ति? योगविषये तेषां श्रद्धा अस्ति। आयुर्वेद चिकित्सा पद्धतिः इति अस्माकं प्राचीना पद्धतिः अस्ति, तत्र श्रद्धा अस्ति। देशरक्षणनिमित्तं सैनिकरूपेण अहं गच्छामि इति तत्र प्रवेशः अस्ति। एवं भिन्नभिन्नस्थानेषु देशभक्तिदृष्ट्या देशसंरक्षणदृष्ट्या अस्माकं शास्त्रसंरक्षणदृष्ट्या यूनां चिन्तनमस्ति। तेन कारणेन देशभक्ति भावना दृष्ट्या यदा पश्यामः यूनाम् अधिकत्वमेव अस्ति, न्यूनत्वं नास्ति इति श्रीकृष्णः प्रतिपादितवान्। किन्तु जैमिनीगणतः अभिरामी भगिनी आगच्छति, एवं नास्ति, दृढता एव अस्ति इति प्रतिपादयति। नमस्ते। इदानीं भारतदेशे युवकानां देशभक्तिः न्यूना जाता। तत्र योगाभ्यासे तथा आयुर्वेदे तेषां परिचयः अस्ति चेदपि न्यूनजनाः एव तत् जानन्ति। ते अत्र प्रचरणं बहु न कुर्वन्ति, बहिः गत्वा कुर्वन्ति इत्येव अहं वक्तुम् इच्छामि। अत्रत्य जनाः ते बहु अत्रत्य जनानां योगविषये आयुर्वेदविषये बहु न्यूनमेव जानन्ति। तथा तु अस्माकं युवकानां भारतस्य मूल्यानि किञ्चिदेव जानन्ति। तत्र जलं पीत्वा अस्तु वा? தண்ணி குடிக்க வைக்கிறாங்க. बहवः अत्रत्य मूल्यानि न जानन्ति। किमित्युक्ते ते रैट् ब्रदर्स् एव विमानं प्रथमतया परामर्शं कृतवन्तः इति चिन्तयति। किन्तु अस्माकं रामायणे पुष्पकविमानम् अधिकृत्य पूर्वमेव चिन्तनं कृतवन्तः। तथा सर्वेषु शास्त्रेषु एवमेव
अस्माकं मूल्यानि सन्ति ते तु न पठन्ति एव, ते तु न जानन्ति एव। तत्तु किञ्चिदपि बाल्यकालात् आरभ्य अस्माकं मूल्यानि पाठयति चेत् सम्यक् एव। अस्माकं गृहादेव तत् प्राप्तव्यम् इति अहं चिन्तयामि। इदानीं तु अस्माकं भारते देशभक्तिविषये इति वदति चेत् अत्र तु पार्टीशन् इव दृश्यते। हिन्दुजनाः, इस्लामिकजनाः, क्रिस्टियन् जनाः एवमेवं वयं भारतीयाः इति चिन्तनम् अत्र तु नास्ति, अत्र तु न्यूना एव। इदानीं भारतस्य भाषापारम्पर्यं, कलापारम्पर्यं, शास्त्रपारम्पर्यम् इत्यादि कृत्य इत्यादीनि विषये पूर्वमेव जानन्ति चेत् इतोपि देशभक्तिः आगच्छति इति अहं चिन्तयामि। धन्यवादः। आश्वासनं स्वीकुर्मः। सम्यक्। आधुनिकयूनां मनसि चिन्तनं तु भिन्नमस्ति। यद्यपि योगासनविषये वदामः, योगदिनम् इति प्रतिवर्षं वयम् आचरणं कुर्मः, किन्तु यूनां तस्मिन् विषये श्रद्धा नास्ति, तस्मिन् विषये न जानन्ति। एवम् एकं विषयं पश्यामः चेदपि तेषां तादृश विचारः नास्ति। तेन कारणेन यदि तान् प्रचोदयामः तदा अग्रे भक्तिभावनया ते कार्यं कुर्युः इति उक्तवती। किन्तु इदानीं भक्तिभावना अधिका एव इति पाणिनिगणतः अनुश्री भगिनी न्यूनापक्षः किल, अस्तु, अधिका एव इति वक्तुं भरतगणतः शिवलिङ्गः आगच्छति। शिवलिङ्गदर्शनमपि कुर्मः, तस्य भाष्यश्रवणमपि। नमस्सभायै। प्रायः अत्र सभा किमर्थम् आयोजिता इति सर्वे जानीमः। युवकानां शक्तिः अधिका वा न्यूना वा इति। एतादृशी प्रवृत्तिः तदा एव भवति यदा देशस्य उन्नतिं छात्राः, बालकाः, युवकाः, युवत्यः चिन्तयन्ति, तर्हि एतादृश सभाचालनेषु प्रवृत्तिः भवति, राष्ट्रस्य अभिवृद्धिः एवं भवति। अहं शीघ्रं वदामि। वयं राजकीयक्षेत्रं पश्यामः चेत् इदानीं ट्रेण्ड् परिवर्तितमस्ति। पूर्वं तावत् गृहस्य एव पुत्रः एवं राजकीयं कुर्वन्ति स्म, इदानीं तावत् तथा नास्ति। कुतः? अन्नामलै, तेजस्वी सूर्यः, एतादृशः बहवः युवकाः राजकीयं प्रविष्टवन्तः। किमर्थम्? अस्माकं भारतं प्रथमं स्थानं प्राप्नुयात् इति वयम् उदाहरणं चिन्तयामश्चेत्, वित्तविषये अस्माकं पञ्चमं स्थानमासीत् पूर्वं। यदा नरेन्द्र मोदी महोदयः आगतवान्, इदानीम् अस्माकं तृतीयं स्थानं प्राप्तमस्ति। अतः एव युवकानां देशभक्तिः दृश्यते। एवमेव तान्त्रिकक्षेत्रं पश्यामः। पूर्वतनग्रन्थानाम् अध्ययनं तावत् न्यूना आसीत्। इदानीं संस्कृते वेब्सैट् अथवा संस्कृतं गूगल् ट्रान्स्लेट् करोति। एतादृश आन्लैन् तान्त्रिकेषु विषयेषु युवकाः, युवत्याः अतीव आसक्तिं दर्शयन्तः सन्ति। वयं लघु उदाहरणं पश्यामश्चेत् अत्रैव निकटे कोयमत्तूर् प्रदेशे घटना समृद्धा। यदा मतदानमासीत् केषाञ्चित् नाम एव न आसीत्। पूर्वं मतदानम् एव न कुर्वन्ति स्म, इदानीं नाम नास्ति इति कृत्वा युवकाः कोर्ट् गत्वा कोलाहलं कृतवन्तः। अतः देशस्य अभिवृद्धिं वयं द्रष्टुं शक्नुमः। सद्यः एव पश्यामः अयोध्यायाः घटनां। 77,500 वर्षाणि पूर्वं तस्य घटना प्रवृत्ता।
तदारभ्य एतावत्पर्यन्तं सम्यक् कर्तुं युवकाः युवत्याः आन्दोलनं चालितवन्तः। किमर्थं तमिळुनाडुतः, किमर्थं कर्णाटकतः, किमर्थं केरलतः युवकाः सर्वे अयोध्यां गत्वा कोलाहलं कृतवन्तः। मुस्लिं जनानां समाधिं नाशितवन्तः। अस्माकं परम्परा, अस्माकं देवस्थानं, तेषां रक्षणम् अस्माकं कार्यम् इति कृत्वा कोलाहलं कृत्वा आन्दोलनं कृत्वा तत् अस्माकमेव इति कोर्ट् द्वारा साधितवन्तः। अतः देशस्य अभिवृद्धिः जायमाना। एतावदेव न, रष्या उक्रेन् यदा कोलाहलः आसीत् तत्काले भारतीयाः विदेशे आसन्, उन्नत अध्ययनार्थं गतवन्तः, किन्तु तेषाम् आगमनार्थं भारतीयाः साहाय्यं कृतवन्तः। शिक्षणक्षेत्रे गुरुकुलानि, बालकेन्द्राणि, नायकत्वाभिवृद्धिं वयं पश्यामः। चन्द्रयानस्य उपरि उपग्रहं दत्तवन्तः। आर्टिकल् 370 निवारितवन्तः। देवस्थानानाम् उत्खननं कुर्वन्तः स्मः। आङ्ग्लभाषायाः अध्ययनं तत्र संस्कृतक्षेत्रं प्रविष्टाः वयं। परिसरक्षेत्रं पश्यामः चेत् वृक्षारोपणं, क्रीडाक्षेत्रं, कलाक्षेत्रं, शिक्षणक्षेत्रं, सर्वक्षेत्रेषु यथानं प्रवृत्तिः अस्ति। अध्ययने होम् स्कूलिङ्ग् इदानीम् आरब्धमस्ति। सद्य एव उक्तवती, भोजनस्य मन्त्रं कृत्वा भोजनस्य आरम्भं कुर्मः। संस्कृतिः एषा। अतः इदानीं प्रायः एताः चिन्तयन्ति नास्ति इति, किन्तु उदाहरणानि सहस्राणि दातुं शक्नुमः। अतः देशस्य अभिवृद्धिः अस्ति। न तावत् योगं पार्लिमेण्ट् मध्ये अङ्गीकारः न कृतवन्तः, किन्तु इदानीं प्रायः 120 देशेषु योगदिनाचरणम् आचरन्ति सर्वेषु देशेषु। तत् भारतीयम्। पुनः तावत् हनुमान् चालीस् मध्ये पश्यामश्चेत् सूर्य भूम्योः ग्रहः। धन्यवादाः। एवं बहवः विषयाः सङ्गृहीताः सन्ति। सर्वं सत्यमेव। योग दिनमिति आचरणं कुर्मः। 20-100 देशेषु वा सर्वे युवकाः कुर्वन्ति वा? किमर्थं भवान् दृश्यं दृष्टवान् वा? अहं न पृच्छामि। न्यूनता एव अस्ति। यद्यपि उच्चैः भाषणं करोति वयम् अङ्गीकुर्मः वा? न, न्यूनता एव अस्ति इति भाषणं कर्तुं पाणिनिः गणतः आगच्छति अवश्यम्। नमस्तेभ्यो। अहम् अत्र स्थापयामि अस्मिन् समाजे युवकानां देशभक्तिभावना न्यूना एव अहं स्थापयामि। किमर्थम् इत्युक्ते अस्माकं महापुरुषाः अहोरात्रं संयुक्तप्रवर्तनेन स्वातन्त्र्यम् अस्माकं कृते दत्तवन्तः। एतादृशम् आन्दोलनम् अस्मिन् एव समाजे प्रचलन्ति चेत् तादृशं फलस्य माधुर्यं रुचिः च पादं वयं शक्नुमः वा इति। किमर्थम् इत्युक्ते युवकाः विभिन्नक्षेत्रेषु व्यापृताः सन्ति। वक्तुं शक्नुमः अस्माकं युवकाः विद्यानिमित्तं विदेशं गत्वा तत्र विद्यां प्राप्य उद्योगं प्राप्य स्वकार्यम् इति चिन्तयित्वा पौरत्वं तत् स्वीकृत्य स्वराष्ट्रे कुतः सः उद्भूतः इति विस्मृत्य तत्रतः इति जीवन्ति च। अनन्तरं पुनः कस्मात् राष्ट्रभक्तिः भावना छात्राणां मनसि आगन्तव्यम् इति। अतः राष्ट्रभक्तिः इति भावना छात्राणां मनसि गृहतः बालकानां मनसि गृहतः आगन्तव्यम् इति अस्ति। गृहतः कः तेषां कृते पाठयति? माता पिता च। परन्तु अद्यतन माता पितरौ स्वकार्ये व्यापृताः सन्ति। ते
पठन्ति। अस्माकं स्वामी विवेकानन्दः उक्तवन्तः अस्ति युवकानां कृते उत्तिष्ठता जागृता प्राप्यवरा निबोधितान्ति। पश्यन्तु किमपि सामाजिक समस्या अस्ति चेत् प्रथमं बहुवना युवकानां युवकान् द्रष्टुं शक्नुमः, परन्तु तस्मिन् कार्यस्य सम्पूर्णतया आदौ कति युवकाः सन्ति ते अपि तस्य अन्तिमे आसन् इति। वसुधैव कुटुम्बकम् इति चिन्ता अस्माकं मने आगन्तव्यं चेत् स्वराष्ट्र एकता इति भावना मने आगन्तव्यं, परन्तु एतानि उक्तानि कारणैः तत् चिन्ता आधुनिकसमाजे न्यूनम् इति ज्ञातुं शक्यते। आधुनिक समाजे यूनां योगदानं यूनां कार्यकरणं यदा परिशीलयामः तत्र देशभक्तिदृष्ट्या न्यूनता एव अस्ति इति। तस्य कारणं केवलं युवकाः न, तेषां मातरः पितरः इति। कारणं ते अपि मातापि पितापि न बोधितवन्तः एवं देशभक्ति भावनया जीवनं करणीयमिति। अतः विदेशं गच्छन्ति, तत्र एव जीवनं भवतु, स्वकीय भूमिं विस्मरन्ति इति न्यूनतायाः कारणं सम्यक् प्रतिपादितवती। इदानीं मम समयः किं वा वदामि, किन्तु तत् पूर्वं कार्यकर्तॄणां पक्षतः अभिप्रायः अस्ति वा? अनन्तरं विजि भगिनी अहिंसति न्यूनता एव इति प्रतिपादयितुं स्वागतं करोमि। नमस्सभायै मैक् आवश्यकं वा? नमस्सभायै अत्र नास्ति इति अस्माकं पक्षजनाः कोऽपि न उक्तवन्तः। देशभक्तिः नास्ति इति प्रतिपादनं न कृतवन्तः, न्यूनता अस्ति इति विषये एव कृतवन्तः। देशभक्तिः नास्ति चेत् कथं वयं भारतदेशे जन्म प्राप्नुमः? देशभक्तिः अस्ति, इदानीं मन्दं मन्दं तस्य शक्तिः यूनां मध्ये न्यूनता अस्ति इति एव अस्माकं पक्षतः वादः अस्ति। अत्र विवेकानन्दस्य अनुश्री उक्तवती मातॄणां पितॄणाम् अस्माकं परम्परा जनानां बोधनं न्यूनता अस्ति इति। सत्यमेव, युवानां पाठनं मातृपितृभिः एव। उदाहरणार्थं विवेकानन्दस्य माता नरेन्द्र इति नाम्ना यदा बालकः आसीत्, विद्यालये भवान् किं भवति इति पूर्णछात्राणां पृष्टवन्तः। अहं वैद्यः भवामि, अहं प्रैम् मिनिस्टर् भवामि, अहं विदेशं गच्छामि, किमपि एकैक उत्तरं लघु बालकाः उक्तवन्तः। अस्माकं नरेन्द्रः उक्तवान् अहम् अश्वरूढः भवामि, अश्वचालकः भवामि। सर्वे हसितवन्तः। तस्य लज्जा जातं। मातुः समीपे गत्वा उक्तवान्, माता मां यदा मातः उक्तवान् तदा सर्वे अपि मां दृष्ट्वा हसितवन्तः इति। तदा माता उक्तवती, चिन्ता नास्ति, भवान् कृष्णः इव, भगवद्गीतायां कृष्णः इव देशोपदेशं कर्तुं, भारतदेशस्य वैभवं वक्तुं भवान् अश्वचालकः भवतु इति उक्तवती आसीत्। तादृश मातृशक्तिः अपि न्यूनता अस्ति। तत्र देशभक्ति न्यूनता यूनां मात्रं नास्ति, तस्य बेस् इति वदामः तत्र अस्ति। एवम् एकवारं विवेकानन्दः कानिचन जनैः सह प्रयाणं कुर्वन् आसीत्। सर्वान् पृष्टवान् एकैकं, भवान् किं करोति इति। स उक्तवन्तः, वयं सर्वे विदेशं गच्छामः। किमर्थं गच्छति?
विद्यार्थं हयर् स्टडीस् निमित्तं गच्छामः इति तदा अनन्तरं किं कुर्वन्ति अनन्तरं किं कुर्मः वयं तत्र एकः उत्तम उद्योगं प्राप्नुमः धनं प्राप्नुमः अस्तु अनन्तरं किं कुर्वन्ति अनन्तरं किं कुर्मः तत्र एव उत्तमगृहं निर्माणं कृत्वा वयं यदा धनवान् भवामः इतः भारतदेशतः कन्याः आगच्छन्ति वा न वा तटस्थकन्याः मां विवाहं करोतु मम पृष्ठतः आगच्छन्ति तदा तत्र एव अनन्तरं पुत्रपौत्रं तत्रैव वर्धनं कुर्मः अनन्तरं किं करोति अनन्तरं किम् अस्ति भारतदेशे अस्ति किल मम ग्रामं प्रति आगच्छामः अनन्तरं किमर्थं भवान् अनन्तरम् इति पृच्छन् अस्ति वयम् एकदा मरणमेव अन्तिमे प्राप्नुमः पुनः प्रश्नान् पृच्छति मरणं प्राप्तुं भारतदेशतः तावत् प्रयाणं कृत्वा अस्माकं जीवनं समर्पयित्वा अत्र आगन्तव्यं वा अत्रैव भूत्वा यद् अस्माकं शक्तिः अस्ति मातृपालनं देशपालनं समाजपालनम् इति विषये भवन्तः श्रद्धां कर्तुं शक्नुवन्ति किल इति शतजनानां पृष्टवान् कति जनाः युवकाः गतवन्तः इति इदानीमपि वयं न ज्ञायते अस्माभिः न ज्ञायते तादृशस्थित्यां वयं स्मः अत्र यदा देशभक्तिः आवश्यकं गृहे एव आरम्भं करणीयम् इदानीं न्यूनता अस्ति इति नास्ति इति विषयः नास्ति युवकाः अत्रस्थ युवकाः युवतयः चिन्तयन्ति चेत् 10-15 वर्षेभ्यः अनन्तरं वसुधैव कुटुम्ब निर्माणं भवितुम् अर्हति गृहात् एव तस्य संस्कारः सूपर् ब्रैन् योगा कति जनाः वयं दृष्टवन्तः सूपर् ब्रैन् योगा विषये कोऽपि जानन्ति वा कोऽपि न जानन्ति किल अस्माकं तोपकरणमेव लिफ्ट् योर् रैट् hand slowly hold your left ear lift your left hand slowly hold it slowly down up अस्माकम् अस्ति तोपकरणम् इति नाम्ना तदस्ति दौपिकरणं करोति लेफ्ट् ब्रैन् रैट् ब्रैन् कार्यं करोति इति पूर्वजाः न उक्तवन्तः किन्तु अस्माकं यद् विषयः स्वीकृत्य आन्लैन् द्वारा पश्यन्ति तद् वयं स्वीकृत्य अत्र पाठयामः तत् कारणं किम् अस्माकं गृहे किम् अस्ति इति युवकाः न जानन्ति किमर्थं न जानन्ति मातरः न बोधितवन्तः मातरः किमर्थं न बोधितवन्तः ते पठितवन्तः अलेक्साण्डरस्य विषये एव 17 वारं तस्मिन् विषये एव पठितवन्तः अस्माकं भगत् सिंह विषये न ज्ञातवन्तः शिवाजी विषये न पाठितवन्तः पाठ्यबिन्दु तादृशं न आसीत् इदानीं वयम् एकं निर्णयं कुर्मः अस्ति नास्ति इति विषयं नास्ति न्यूनता यत्र यत्र सत्त्वरम्भीयाम जीवनस्य लक्ष्यमेव लोकसेवनं व्रतम् इति मत्वा इदानीम् अधिकं वक्तुं न किन्तु अधिका एव अस्ति इति वक्तुम् आगतवान् अस्ति किल अहं शीघ्रं समापयामि यतः बिजि भगिनी मम कार्ये बहु सुलभं कृतवती सा उक्तवती यत् वयं वदामः आधुनिकयूनां देशभक्तिः नास्ति इति न न्यूना इत्येव अस्माकम् आतङ्कमस्ति सा वदति एते ये न्यूना अस्ति इति वदन्ति तेषां देशभक्तिः अधिका वा न वा अधिक एवं चेत् ते कान् दृष्ट्वा देशभक्तिः न्यूना इति वदन्ति ते युवकाः न सन्ति वा अत्र वयं पश्यामः एते अपरस्मिन् पार्श्वे ये उपविशन्तः सन्ति ते युवकाः वा न वा एवं चेत् अत्र विद्यमानगणशिक्षकाः अपि युवशक्त्यां विश्वासं कुर्वन्ति वा न वा भारतम् इत्युक्ते देशभक्तिः देशभक्तिः इत्युक्ते भारतम् द्वयोः एवं सेपरेशन् कदापि न शक्यते एव आम् वा न वा एतत् किं वदन्तः सन्ति तमिळ्नाडु राज्ये उपविश्य एतत्तु देशभक्तानां समृद्धिस्थानमस्ति काले काले देशभक्ताः आगत्य गच्छन्तः भवन्ति इति एकं स्थानमस्ति न केवलं तमिळ्नाडु भारतम् एषा स्थितिः एव यत्र सुब्रह्मण्य शिवः सुब्रह्मण्य भारती वावूसी इत्यादि जन्म प्राप्तवन्तः तस्यां भूम्यां उपविश्य भारते विद्यमानयूनां देशभक्तिः न्यूना जाता इति एकः गणः वदति चेत् वयं किं कर्तुं शक्नुमः अस्माकम् एकैकस्यापि विश्वासः अस्ति युवशक्त्यां विश्वासः अस्ति भारतस्य युवशक्तिः भारतं विश्वगुरुं करिष्यति इति विश्वासः अस्ति अतः एव अत्र उपविशन्तः स्मः नो चेत् किमर्थं युवकाः एवमेव भवन्ति किमर्थम् अस्माभिः परिश्रमः करणीयः संस्कृतविषयं तु असाध्यमेव इति उक्त्वा
शताधिकाः सहस्राधिकाः लक्षाधिकाः देशभक्ताः जाताः। खगोले विद्यमान नाम आकाशे विद्यमान नक्षत्राणि वयं गणयितुं शक्नुमः, किन्तु भारते जन्म प्राप्तवतां महापुरुषाणां वयं तु गणनां कर्तुं न शक्नुमः। तादृशी भूमिः अस्ति। अस्तु, तत्सर्वं तदानीन्तनकालः। इदानीम् आधुनिकयुवानः तु सर्वदा क्रीडामग्नाः, सर्वदा चलनचित्रनटानां पृष्ठतः एवं धावन्ति इति अत्र ये वदन्ति ते किञ्चित् चिन्तयन्तु। देशभक्तिः इति तस्य का भावना अस्ति? यं समाजं पश्यति सः समाजः एव तस्य देशः। इदानीन्तन युवा यः अस्ति, देशं समाजमेव देशमिति तस्य भावना अस्ति। कुत्रापि यत्र कुत्रापि यः कोऽपि असमीचीनं किमपि भवतु झटिति दूरवाणीं स्वीकरोति, एकं हाश्ट्याग् स्थापयति। तदानीन्तनकाले कति युवकाः एवं भारते यत्किमपि भवति चेत् वाय्स् औट् कर्तुं तेषां मीडियं न आसीत्। इदानीं सर्वत्रापि मणिपुरं भारते कुत्र अस्ति अहं न जानामि। अत्र यत् भवत् तत्र किं जातम् अहं न जानामि। तत् एवं चेदपि तत्र मम सहोदर्याः एवं स्थितिः जाता, तदर्थम् अहं वाय्स् औट् करोमि इति इदानीन्तन युवकस्य मनसि देशभक्तिभावना अस्ति एव। यदा संस्कृतभारत्याः आरम्भकर्तारः युवानः एवं डिग्री समाप्य उद्योगार्थं न गतवन्तः, किं कृतवन्तः? समाजाय संस्कृतम् आवश्यकं, तदर्थम् अस्माकं जीवनं गच्छति चेदपि चिन्ता नास्ति, समाजाय वयं संस्कृतं दद्मः एव, वयं यत् पठितवन्तः तत् सर्वेभ्यः दद्मः एव इति तेषां सङ्कल्पः आसीत्। आसीत् वा न वा? ते युवानः न वा? ते युवकाः वा न वा? इदानीम् आधुनिकयुगे पश्यामः, समीपकाले एकः बालकः, सः किं कृतवान्? धीवराः सन्ति तमिळ्नाडु राज्ये तु धीवर समस्या तु अधिका अस्ति। किमित्युक्ते एक रेखा भवति, नाम सीमा भवति, बार्डर् अतिक्रम्य गच्छन्ति चेत् श्रीलङ्कन् नेवी अस्ति, ते आगत्य एतान् मारयन्ति इति बृहती समस्या अस्ति। तस्य निवारणं कथम् अहं कर्तुं शक्नोमि इति एकः युवा चिन्तितवान्। सः किं कृतवान्? एकयन्त्रस्य आविष्कारम् अहं करोमि। तं यन्त्रं यदि वयं तस्य धीवरस्य नौकायां वयं स्थापयामः, सः जानाति यद् भारतस्य सीमा या अस्ति तां सीमां सः धीवरः जानाति, सः सीमाम् अतिक्रम्य न गच्छति, सः मम धीवरः, मम देशस्य धीवरः अस्ति, तस्य रक्षणं मम कार्यमिति आधुनिकयूनां मनसि धारणा अस्ति एव। सा एव देशभक्तिः। इतोपि समयः नास्ति इति कारणेन एतावता समापयामि। आधुनिकयूनां मनसि तु देशभक्तिः अस्ति एव। एवं चलनचित्रनटानां पृष्ठतः धावन्ति, पुनः क्रिकेट् क्रीडकाः ये सन्ति तेषां पृष्ठतः धावन्ति एव। तथापि अस्माकं मार्गदर्शनं यदि सम्यक् भवति, यूनां मार्गदर्शनं वयं यदि कुर्मः, तर्हि भारतं विश्वगुरुं एतया युवशक्त्या वयं कर्तुं शक्नुमः इति उक्त्वा विरमामि। धन्यवादः। समयः अधिकः जातः, अतः संक्षेपेण मम विचारान् वक्तुम् इच्छामि। पक्षद्वयेपि स्वकीयविचारान् सम्यक् प्रतिपादितवन्तः। अधिकमस्ति देशभक्तिः इति ये उक्तवन्तः, ते समाजं सम्यक् न दृष्टवन्तः, वार्तापत्रिकां सम्यक् न पठितवन्तः। इदानीं तमिळ्नाडु राज्ये युवकाः गञ्जा उपयोगं कुर्वन्ति। सर्वत्र ग्रामेषु न केवलं नगरेषु तादृश दुरभ्यासः अस्ति। एवं प्रतिदिनं वार्तापत्रिकासु वार्ता आगच्छति। युवशक्तिः कुत्र गच्छति? कस्य पृष्ठतः गच्छति?
क्रीडन्ति जानन्ति वा? क्रीडाङ्गणं गत्वा न क्रीडन्ति। अस्ते एव एक वस्तु अस्ति किल, सर्वदा तदेव। यद्यद् न द्रष्टव्यं तत् सर्वं पश्यन्ति। या क्रीडा न क्रीडनीया तां क्रीडां क्रीडन्ति। तादृशी परिस्थितिः इदानीं। कथं वयम् अङ्गीकुर्मः? यूनां देशभक्तिभावना अधिका। पूर्वं यदा अध्यापकः आगच्छति भयभक्त्या छात्राः तिष्ठन्ति, किन्तु अधुना यदा छात्राः आगच्छन्ति अध्यापकाः अध्यापिकाः पलायनं कुर्वन्ति। कदा ताडयन्ति ते वयं न जानीमः। रक्षां प्राप्नुमः इति धावन्ति। तादृशी परिस्थितिः अस्ति। कुत्र अस्ति संस्कारः? कुत्र अस्ति कलाचारः? एवं ये श्रद्धा अधिका, देशभक्ति अधिका इति वदन्ति, एतादृशं दृश्यं न दृष्टवन्तः इति तेषां पक्षतः। यः विचारः अस्ति तस्य विचारस्य सारम् उक्तवान्। किन्तु अपरपक्षे अपि द्रष्टव्यं किल। आधुनिककाले युवकाः कीदृशाः सन्ति? बहूनि उदाहरणानि उक्तवान्। धीवराणां निमित्तम् एकः युवकः सीमा प्रदेशः कुत्र अस्ति इति अवगमयितुम् एकयन्त्रस्य, न केवलं तत्, यदा वृक्षः अस्ति प्राचीनकाले बहु सहजतया वृक्ष आरोहणं कुर्वन्ति। यद्यपि उन्नतः वृक्षः भवति तथापि वृक्षारोहणं कुर्वन्ति। किन्तु तत्र किञ्चित् क्लेशः अपि अस्ति। यदि किञ्चित् अश्रद्धा भवति जीवनं गच्छति एव। अतः एकस्यापि जीवनं एवं मा भवतु, तस्य चिरञ्जीवी भवतु सः। तदर्थम् एकः युवकः किं कृतवान्? कष्टं विना आरोहणार्थं यन्त्रस्य निर्माणं कृतवान्। कृषिक्षेत्रे कृषकाः कार्यं कुर्वन्ति। यत्र यत्र तेषां कष्टमस्ति तत् सर्वं परिशील्य कष्टनिवारणार्थं यन्त्रनिर्माणं कृतवन्तः युवकाः। न केवलं यन्त्रनिर्माणदृष्ट्या इति न, यत्र यत्र अस्माकं सौकर्यम् आवश्यकं, यदि यद् अस्माकं समाजस्य सौकर्यं भवति, वयम् अग्रेसराः भवामः, तदर्थं चिन्तितवन्तः, चिन्तयन्तः सन्ति युवकाः। तदर्थमेव केन्द्रसर्वकारपक्षतः राज्यसर्वकारपक्षतः अपि व्यवस्था कृता अस्ति। यंग साइंटिस्ट अवार्ड इति अस्ति। प्रतिवर्षं ते यच्छन्ति। कति जनाः प्राप्नुवन्ति? एषा वार्ता न आगच्छति वार्तापत्रिकासु। किन्तु यदा छात्राः अध्यापकं ताडितवान् चेत् बृहत् आगच्छति। किन्तु कथं साधितवन्तः अस्माकं युवकाः विज्ञानक्षेत्रे तद् न आगच्छति। महोदय, मम देवरः प्राप्तवान्। ओ, अभिनन्दनानि, अभिनन्दनानि। कस्मिन् क्षेत्रे? ओ, उत्तमम्। एक साक्षात् साक्षीभूता अस्ति भगिनी। इतोपि विषयद्वयम् उक्त्वा समापयामि। क्रीडा क्षेत्रे मारियप्पन् इति एकः, भवन्तः श्रुतवन्तः स्युः, विकलाङ्गः, हाई जंप मध्ये पैरा ओलिम्पिक मध्ये स्वर्णपदकं प्राप्तवान्।
कस्य निमित्तम्? अस्माकं देशस्य निमित्तम्। तस्य जीवनचरित्रं पठन्तु। कीदृशी परिस्थितिः आसीत्? अत्यन्त सामान्य ग्रामे तस्य जननमासीत्। तस्य ग्रामः सेलम डिस्ट्रिक्ट मध्ये एव अस्ति। तस्य ग्रामस्य नाम पेरिय वडक्कम्पट्टि इति। अत्यन्त लघु ग्रामः। सः विकलाङ्गः, जन्मना विकलाङ्गः इति कारणेन पिता त्यक्त्वा गतवान्। माता गृहे गृहे कार्यं कृत्वा पात्रप्रक्षालनं कृत्वा तस्य वर्धनं कृतवती। मम जीवनम् उत्तमं जीवनं भवेत्, आदर्श जीवनं भवेत् इति सः संकल्पं स्वीकृतवान्। यद्यपि विकलाङ्गः अस्ति तथापि हाई जम्प् मध्ये सः साधनां कृतवान् अस्ति। तादृशाः युवकाः अस्माकं देशस्य औन्नत्यम् आवहन्ति। अन्या एका भगिनी, सापि कीदृशी इति चेत् पाच्चरी इति वदामः किल, तत्र सुवर्णपदकं प्राप्तवती अस्ति। पैरा वर्ल्ड चैंपियनशिप इति अस्ति। तस्याः बाहुद्वयं नास्ति, जन्मतः तस्याः बाहुद्वयं नास्ति। किन्तु कथं इषु प्रयोगं कर्तुं शक्नोति? सा तस्याः ग्रामः काश्मीर, जम्मू काश्मीर मध्ये अस्ति। तत्रत्य भारतीय सैनिकाः तस्याः निमित्तं ट्रेनिंग किञ्चित् दत्तवन्तः। सा पादेन प्रयोगं कर्तुम् अभ्यासं प्राप्तवती। पैरा वर्ल्ड चैंपियनशिप मध्ये सा स्वर्णपदकं प्राप्तवती। स्थानीयकुलाकन्यायं वदामः। द्वित्राणि उदाहरणानि एव। यदा अद्य अहं प्रातः आरभ्य गूगल मध्ये सर्च कृतवान्, कति जनानां जीवनमस्ति, युवकानां युवतीनां जीवनं पश्यामः चेत् यद्यपि तेषां पृष्ठभूमिः अत्यन्त दारिद्र्यदशायां ते जीवनं कृतवन्तः, किन्तु देशनिमित्तम् अहं किमपि साधयामि इति साधितवन्तः सन्ति। अन्तिमे एकम् उक्त्वा समापयामि। मद्रास् IIT मध्ये एकः युवकः इदानीमेव PhD समापितवान्। रामशेषन् इति तस्य नाम। तस्य इदानीन्तनकार्यं किं जानाति वा? यद्यपि इलेक्ट्रिकल् विषये सः PhD प्राप्तवान्, किन्तु अस्माकं शिबिरम् आगतवान्। तस्य संस्कृतविषये अभिरुचिः जाता। अनन्तरं सदा सर्वदा सः पठन् अस्ति, आन्लैन् माध्यमेन पठन् अस्ति। इदानीं लघुसिद्धान्तकौमुदीं पठन् अस्ति। पठनसमये एव सः एक आर्टिकल् लिखितवान् अस्ति, व्याकरणशास्त्रे गणितशास्त्रम् अस्ति इति एक इंटरनेशनल जर्नल मध्ये तस्य लेखनं प्रकाशितमस्ति। IIT मद्रास् मध्ये एकः युवकः अस्ति, आदित्यनिधि प्रोफेसर् एकः अस्ति ह्युमानिटीस् मध्ये। सः इंजिनियरिंग समाप्य अनन्तरं MBA समापितवान्। तस्य तृप्तिः न। भारतीयशास्त्रस्य अध्ययनं करणीयमिति अध्ययनं कृतवान्। अस्माकम् एस्ट्रोनॉमी दृष्ट्या, गणितदृष्ट्या मुम्बै IIT मध्ये तत्र एकः युवकः अस्ति, मार्गदर्शनार्थं रामसुब्रह्मण्यन् महोदयः इति। तस्य मार्गदर्शनेन PhD प्राप्तवान्। इदानीं सः बहूनां मार्गदर्शनं कुर्वन् अस्ति अस्माकं भारतीय शास्त्र संरक्षण दृष्ट्या। तस्य सकाशे अस्माकं संस्कृत भारत्याः कार्यकर्ता एकः अस्ति, युवकः, अत्यन्त युवकः अस्ति, श्रीरामः इति। सः इदानीं यद्यपि सः IIT मध्ये पूर्वं प्रोजेक्ट् कृतवान्, अग्रे तस्य चिन्तनमासीत् अहं PhD निमित्तम् अग्रे गच्छामि इति। किन्तु आदित्यन् महोदयस्य प्रेरणया
अहं भारतीय विषये एव अहं PhD करोमि इति इदानीम् अस्ट्रोनमि विषये अस्ट्रोफिजिक्स् विषये इदानीं PhD कुर्वन् अस्ति। आधुनिक युवकानां मनसि भारतीय विचारदृष्ट्या उत्तमा श्रद्धा अस्ति। अतः एतादृशानि उदाहरणानि पश्यामः चेत् कुत्रापि न्यूनता अस्ति। निश्चयेन अस्माकं युवकानाम् आधुनिक युवकानां मनसि देशस्य विषये श्रद्धा अस्ति, देशभक्तिभावना अधिका एव अस्ति। तथापि यूनां मार्गदर्शनं दुर्मार्गदर्शनं कर्तुमपि केचन सन्ति। अतः तान् त्यक्त्वा, यथा नरेशन् महोदय उक्तवान् किल, भवान् दृष्टः अस्ति वा, त्यक्त्वा अहम् अग्रे गच्छामि। अतः वयं सर्वे अग्रे गच्छामः। ये अस्माकं सम्पर्के आगच्छन्ति तानपि सन्मार्गे वयम् अग्रे नयामः इति उक्त्वा सर्वेषां कृते आनन्द धन्यवादान् निवेद्य विरमामि।